महालक्ष्म्यष्टकम् इन्द्र उवाच नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करे सर्वपापहरे देवी महालक्ष्मी नमोस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करे सर्वदुःखहरे देवि महालक्ष्मी नमोस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवि महालक्ष्मी नमोस्तु ते दे। आद्यन्तरहिते देवी आदिशक्ति महेश्वरी योगज्ञे योगसम्भूते महालक्ष्मी नमोस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्ति महोदरे महापापहरे देवी महालक्ष्मी नमोस्तु ते पद्मासनस्ति देवी परब्रह्मस्वरूपिणी परमेसि जगन्मातः महालक्ष्मी नमोस्तु ते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगस्थिते ते जगन्मातः महालक्ष्मी नमोऽस्तु ते महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान्नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठेन् नित्यं महापापविनाशनं द्विकालं यः पठेन् नित्यम् धनधान्यसमन्वितः त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन् नित्यं प्रसन्ना वरदाशुभ श्रीमहालक्ष्म्यष्टकस्तोत्रं सम्पूर्णम्